ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य परिभाषाप्रकरणे वयं भवामः। तत्र अस्माभिः अस्य प्रकरणस्य 15 पाठः गतपाठः कृतः। तस्मिन् पाठे तत्र ङिच्च इति सूत्रस्थः विचारः विशेषेण विहितः। ङिच्च इति सूत्रम् अनेकाल्शित्सर्वस्य इत्यस्य सूत्रस्य अपवादसूत्रं भवति। यद्यपि ङिच्च इति सूत्रेण यत् कार्यं क्रियते तत् कार्यम् अलोन्त्यस्य इत्यनेन अपि सम्भवति, परन्तु अलोन्त्यस्य इत्यस्य अपवादः अनेकाल्शित्सर्वस्य इत्यस्यापि अपवादः ङिच्च इति। नाम अनेकाल्शित्सर्वस्य नाम अलोन्त्यस्य इत्यस्य बाधः तु अनेकाल्शित्सर्वस्य इत्यनेन क्रियते एव, परन्तु तस्यापि ङितां विषये प्रवृत्तिः न भवतु, एतदर्थं तत्र ङिच्च इति आरभ्यते। अपि च कोऽयम् अपवादः इति अस्माभिः येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादो भवति इति काचित् परिभाषा, कश्चन न्यायः अपि विस्तरेण ज्ञातः। अपि च अपवादशास्त्रं नाम येन अवश्यं प्राप्तौ सत्यां यद् अन्यत् शास्त्रं तत्र आरब्धं भवति तस्मिन्नेव स्थले तदपवादशास्त्रं भवति इति लक्षणपूर्वकम् अस्माभिः ज्ञातं। किञ्च ज्ञातं यत् अपवादशास्त्रं विशेषशास्त्रं भवति, उत्सर्गशास्त्रं तु तत्र अपवादशास्त्रं विशेषशास्त्रं भवति, अवश्यं प्राप्तं यत् शास्त्रं भवति तत्तु सामान्यशास्त्रं भवति। नाम यस्य बाधः क्रियते तत् सामान्यं शास्त्रं भवति, यः बाधते अथवा येन बाधः क्रियते तद् अपवादशास्त्रं भवति अथवा विशेषशास्त्रं भवति इति अस्माभिः दृष्टम्। अपि च अलोन्त्यस्य इति अनेकाल्शित्सर्वस्य इत्यनेन बाध्यते, तर्हि तस्य प्रयोजनं किम् इति तु नास्ति। तस्य स्वकीयस्थानेषु अन्यत्र आसीनः इत्यादिषु अथवा द्वीपम् इत्यादिषु तस्य प्रयोजनं भवति। नैव इको यणचि इत्यादिषु आसीनः इत्यत्र अलोन्त्यस्य न भवति, न च द्वीपम् इत्यत्र। इको यणचि तत्र इकः स्थाने यण दध्यत्र इत्यादिषु तस्य प्रयोजनं भवति। अलोन्त्यस्य इत्यस्य अस्माभिः किम् उदाहरणं दृष्टमासीत्? षष्ठीनिर्दिष्टस्य अन्त्यस्य नैव तदपि न भवति। ऐको यणचि इत्यादि अपि न भवति। त्यदादिनामः सः यः इत्यादीनि तस्य उदाहरणानि भवन्ति। सः यः इत्यादिषु तस्य प्रयोजनं भवति। इदञ्च गतपाठे अपि यदि मया उक्तं स्यात् तर्हि तत्रापि परिष्करणीयं भवद्भिः, अवधानं कुर्वन्तु। तत्र भ्रमवशात् अथवा अनवधानात् उक्तं स्यात्, नाम ईदासः इत्यत्र अलोन्त्यस्य इति लब्धावकाशः नैव, तत्र न। यः सः तदस्माभिः मूले एव पूर्वं पठितमासीत्, तत्र अलोन्त्यस्य इति सावकाशं। तर्हि अस्तु, विचारः कः? नाम अनेकाल्शित्सर्वस्य इत्यनेन अलोन्त्यस्य इत्यस्य बाधः कृतश्चेत् तद् व्यर्थम् इति तु न। तस्य सः यः अर्थात् त्यदादिनामः इत्यादिषु तस्य अवसरः वर्तते। एवं तर्हि अनेकाल्शित्सर्वस्य इत्यस्य बाधः यदि ङिच्च इत्यनेन कृतः तर्हि अनेकाल्शित्सर्वस्य इत्यस्य आनर्थक्यम् अस्ति इति तु न। कुतः? यतः अनेकाल्शित्सर्वस्य इत्यस्य तत्र तस्थस्थमिपान्तान्तन्दामः अथवा अस्तेर्भूः इत्यादिषु तस्य अवकाशः अथवा तस्य प्रयोजनं नितान्तं वर्तते। परन्तु ङितां विषये तु सः प्रवृत्तिं कर्तुं नार्हति इति कृत्वा तत्र तत्स्थले तु तस्य ङिच्च इति सूत्रम् अपवादसूत्रम् एव भवति इति अस्माभिः विषयः प्राक्तनपाठे विस्तरेण ज्ञातः। एवञ्च प्रकरणस्यास्य परिभाषाप्रकरणस्य 16 पाठः भवति आरब्धः। तत्र
वयम् अग्रिमं सूत्रम् अग्रिमां परिभाषाम् अथवा अग्रिमं परिभाषासूत्रं पठिष्यामः। तच्च भवति आदेः परस्य इति। तत्र पदच्छेदः द्रष्टव्यः। आदि इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति किम्? आदेः परस्य परस्य इति षष्ठीविभक्तेः एकवचनं भवति। एवं पदपरिचयः अत्र भवति। अलोन्त्यस्य इत्यस्मात् सूत्रात् अलः इत्यनुवर्तते। तत्र तस्मादित्युत्तरस्य इत्यस्य परिभाषायाः एव एषः कश्चन शेषः भवति। कः? आदेः परस्य नाम तस्याः परिभाषायाः एव नियामकपरिभाषा एषा भवति। यथा षष्ठी स्थाने योग इत्यस्याः परिभाषायाः नियामकपरिभाषा अलोन्त्यस्य इति भवति। तद्वत् तस्मादित्युत्तरस्य इत्यस्य नियामकपरिभाषा आदेः परस्य इति भवति। अहं तत्र व्याख्यानायां प्रविशामः। पश्यन्तु तत्र किम् उक्तं। द्व्यन्तरूपसर्गेभ्योप ईत् इत्यादौ तस्मादित्युत्तरस्य इति परिभाषया परस्य नियमितं कार्यं यत् तत् तस्य आदेः एव भवति, न तु अलः अन्त्यस्य, न तु अलोन्त्यस्य तदन्तस्य इत्यर्थः। वदामि पङ्क्तेः समन्वयनं करोमि। ततः पूर्वम् उदाहरणं स्वीकर्तव्यम्। तस्मादित्युत्तरस्य इत्यत्र चर्चितानि यानि उदाहरणानि तानि एव अत्रापि भवन्ति, नास्ति विशेषः। तस्मादित्युत्तरस्य इत्यत्र अस्माभिः उदाहरणद्वयं पठितं। किम्? आसीनः इति, अपि च किं? द्वीपम् इति। तत्र आदौ आसीनः इत्येव पश्यामः। नाम ईदासः इति सूत्रस्य प्रवृत्त्या। कः धातुः? आस् धातुः। कः प्रत्ययः? लट् प्रत्ययः। तस्य स्थाने कः आदेशः? शानचादेशः। केन सूत्रेण? लटश्चतुर्शानचापप्रथमासमानाधिकरणेन इत्यनेन सूत्रेण। किम् अवशिष्यते तस्य? आन। का स्थितिः जायते? आस् आन इति स्थितिः जायते। आस् आन इत्यवस्थायां तत्र आस् इत्यस्मात् परस्य कः आदेशः भवतु? ईदादेशः भवतु। एतावदेव उच्यते। केन? ईदासः इत्यनेन सूत्रेण। स्थितिः का अस्ति अस्माकं सविधे? आस् आन इत्यवस्थायाम् ईदासः नाम आस् इत्यस्मात् परस्य ईत् इति आदेशः भवतु। मया तस्मादित्युत्तरस्य इत्यत्र किमुक्तम्? आन इत्यस्यापि आ इति यः वर्तते तस्य स्थाने ई भवति। परन्तु एवं तु न उच्यते। केन? तस्मादित्युत्तरस्य इत्यनेन अथवा ईदासः इत्यनेन सूत्रेण। ईदासः इति तत्र पञ्चमीश्रवणेन तस्मादित्युत्तरस्य इति परिभाषा खलु उपतिष्ठते। तया परिभाषया किमुच्यते? अर्थात् आसः परस्य यः वर्तते आन तस्य ईदादेशः भवति। तस्य अन्त्यस्य वा आरम्भस्य वा अथवा कस्य वा इति तु न उच्यते खलु। तस्मात् परस्य भवति। तस्मात् परः कः वर्तते? आन इति वर्तते। एवं खलु। तस्य सूत्रार्थं पूर्वमपि उक्तवान् आसम्, अधुनापि कथयन् अस्मि। किं नाम आसः परः यः आन तस्य तत्र ईत् इति आदेशः भवति वा न वा? तर्हि एतावत्तु उक्तं। नाम एतावान् अर्थः तु तत्र पञ्चम्याः केन बोधितः? तस्मादित्युत्तरस्य इति सूत्रेण बोधितः, इति परिभाषया बोधितः। किम् उक्तं तेन तया परिभाषया? पञ्चमी निर्देशेन विधीयमानं कार्यम्। अत्र पञ्चम्यन्तं किम्? आसः इति
पञ्चमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण नाम अन्यत् वर्णः अन्यः वर्णः कः ई इति वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयं परः कः वर्तते तत्र सूत्रे कः परः कः पठितः वर्तते आन इति पठितः वर्तते कुतः यतः तत्र आने इत्यस्य अनुवर्तनं भवति आने मुख इत्यस्मात् आने इत्यस्य अनुवर्तनं भवति तर्हि आने परतः नाम आन परतः तर्हि आन इत्यस्य एव तत्र ईदादेशः भवति स च वस्तुतः अलोन्त्यस्य इति परिभाषया अन्त्यस्य अलः स्थाने प्राप्यमाणः आसीत् आन इत्यत्र अन्त्यः अल् कः आन इत्यत्र अन्त्यः अल् भवति नकारोत्तरवर्ती अकारः तस्य प्राप्यमाणः आसीत् केन अलोन्त्यस्य इति किं कथयति षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः एव आदेशः स्यात् इति तर्हि तत्र षष्ठीनिर्दिष्टं किम् आनस्य तत्र अनुवृत्तिद्वारा लभ्यते आनस्य नाम षष्ठीनिर्दिष्टस्य अन्त्यस्य षष्ठीनिर्दिष्टः वर्तते तत् आन तस्य अन्त्यस्य अलः आदेशः स्यात् आम् आसः परस्य आनस्य आदेशः स्यात् इति तु उक्तं केन तस्मादित्युत्तरस्य परन्तु आनस्य इति तत्र षष्ठीश्रवणेन सूत्रार्थे षष्ठीश्रवणेन यश्च षष्ठ्यन्तनिर्देशः अनुवृत्त्या तत्र लब्धः वर्तते तत्रत्यं क्रमं यदि पश्यन्ति तर्हि गतसूत्रात् तत्र आन इति शब्दः षष्ठ्यन्ततया तत्र विपरिणमय्य अनुवर्तते अतः आनस्य इति षष्ठीनिर्दिष्टत्वात् तत्र अलोन्त्यस्य इति उपतिष्ठते अतः अन्त्यस्य आदेशः कर्तव्यः ईदादेशः तर्हि किम् आसीनः इति प्रयोगः सेत्स्यति वा न तर्हि तु आस आन आस आन ई अन्त्यस्य अकारस्य स्थाने ई भविष्यति तर्हि आसानी तत्र हिन्दीपदं भवति अथवा हिन्द्यामपि उर्दूपदं भवति आसानी आसानी इति अनिष्टः प्रयोगः सिद्ध्येत् तन्न स्यात् तन्मा भूत् अतः अलोन्त्यस्य इत्यस्यापि बाधकपरिभाषा एषा तत्र आगत्य तिष्ठति आदेः परस्य सूत्रार्थं पश्यन्तु किमुक्तं परस्य यद्विहितं तत् तस्य आदेर्बोध्यम् इति नाम तस्मादित्युत्तरस्य इति यया परिभाषया यत्र अयं नियमः कृतः नाम तत्र अस्मात् परस्य कार्यं बोध्यम् इति अव्यवहितस्य परस्य कार्यं बोध्यम् इति यः नियमः कृतः तत्र आदेः परस्य इत्यपि परिभाषा आगत्य अवश्यं स्थास्यति अलोन्त्यस्य इति परिभाषां प्रबाध्य आम् यत्र तु परस्य कार्यं भवतु इति नोक्तं त्यदादिनामः इत्यादिषु तत्र आदेः परस्य इत्यस्य कार्यमेव नास्ति यथा तत्र तु साक्षात् उक्तं त्यदादिगणपठिताः शब्दाः ये सन्ति तेषां तकारस्य दकारस्य च अथवा अन्त्यस्य वर्णस्य मकारादेशः अकारादेशः भवतु इति उक्तं तत्र तु परस्य इति चर्चा नास्ति अतः अत्र नाम तस्मादित्युत्तरस्य इत्यनया परिभाषया तत्र परस्य यद् कार्यं केनचित् सूत्रमाध्यमेन तत्र कार्यते तर्हि परस्य यत् कार्यं तस्य परस्य यः आदिः वर्तते तस्य स्थाने एव भवति एवञ्च अलोन्त्यस्य इत्यस्याः परिभाषायाः अत्र बाधो भवति तेन आन इत्यस्य यः ईदादेशः उक्तः सः ईदादेशः आन इत्यस्य अन्त्यस्य अकारस्य न भवति परन्तु आन इत्यस्मिन् यः आद्यः वर्तते आकारः आवर्णः तस्य आद्यस्य स्थाने भवति यतः सः परस्य आदिः वर्तते आदेः परस्य इत्युक्तम् परस्य आदेः परस्य यद्विहितं तत्तस्य आदेर्बोध्यं तर्हि अत्र परस्य किं विहितं वर्तते ईत् इति विहितं वर्तते तच्च तस्य आदेः एव भवति अतः का स्थितिः जायते आस ईन मेलनेन आसीन सु सस्य ऋत्वे विसर्गे सति आसीनः इति तत्र रूपं सिद्ध्यति ज्ञायते एवमेव तत्र अन्यत् प्रयोगं पश्यन्तु द्वीपं द्विः गताः आपः यस्य तद्द्वीपम् इति भवति किल तत्र द्वि इति शब्दात् परः अप इति शब्दः भवति कः शब्दः अप इति समासान्तप्रत्ययः क्रियते अप् इति शब्दात् अप इति अकारान्तः सिद्ध्यति कथं सिद्ध्यति तत्तु वयं जिन्दरूपसर्गेभ्योपैति इति सूत्रपठनवेलायां तत्र समासान्तप्रकरणे ज्ञास्यामः
एवं तर्हि द्वि अप सूत्रं किं द्व्यन्तरोपसर्गेभ्योपईत् तेन किमुच्यते द्व्यन्तरोपसर्गेभ्यः अर्थात् द्वि इत्यादिभ्यः शब्देभ्यः परः यः अप इति अकारान्तः शब्दः तस्य स्थाने ईत् भवतु इत्युक्तं। तर्हि तत्रापि तत्र अप इति तत्र षष्ठ्यन्तं भवति, षष्ठ्याः लुक् तत्र भवति, तद् अग्रे वयं द्रक्ष्यामः। अतः षष्ठ्यन्तं श्रुत्वा तत्र अलोन्त्यस्य इति धावति। ओह्, मया अप इत्यस्य अन्ते ईकारादेशः कारणीयः, परन्तु तथा तु नापेक्षितं। तथा यदि स्यात् तर्हि का स्थितिः भविष्यति? द्वि अप् ई, द्वि अपि यण भविष्यति, द्व्यपि इति अनिष्टः प्रयोगः लप्स्यते। प्रयोगः कः अपेक्षितः? द्वीप इति अथवा द्वीपम् इति पदं, निष्पन्नं पदम् अपेक्षितम्। एवं तर्हि अत्र परस्य यद्विहितं, परस्य किं विहितं नाम कस्मात् परस्य किं विहितम् अस्ति? अत्र द्वि इत्यस्मात् परस्य अप इत्यस्य, द्वि इत्यस्मात् परः कः? अप इति, तस्य किं विहितं? तस्य अप इत्यस्य ईत् विहितः। सः तस्य आदेः, अप इत्यत्र आदिः कः? अ इति वर्तते, अतः तस्य आदेः स्थाने एव भवति। अतः द्वि ईप सवर्णदीर्घसन्धौ सति द्वीप सु अं पूर्वरूपं द्वीपम् इति रूपं सिद्ध्यति इत्यर्थः। इति एतद् उदाहरणद्वयं मया आदेः परस्य इत्यस्य सूत्रस्य भवतां पुरतः उपस्थापितम्। इदमेव उदाहरणद्वयम् अस्माभिः तस्मादिच्चित्तरस्य इत्यत्रापि बोधितमासीत्, परन्तु तत्र आदेः परस्य इत्यस्य मया चर्चा एव न कृता। आदेः परस्य इत्यस्य स्पर्शः एव न कृतः। तत्र सामान्येन व्युत्पत्तिम् उक्त्वा अग्रे आगतः, यतः तस्य स्पष्टता अग्रे यथा समयं भविष्यति इति कृत्वा अधुना आगत्य सः विषयः अस्माकं स्फुटः कृतः। तत्र मया भवतां सविधे इदमेव उक्तं, नाम तत्र आस् इत्यस्मात् परः यः आन तस्य आ इत्यस्य ई इति भवति इति उक्त्वा अहं सामान्येन अग्रे गतः। कुतः? यदि तत्र चर्चाम् आरभे स्म तर्हि आदेः परस्य इत्यस्य समग्रस्य अपि तत्र व्याख्यानं कर्तव्यं भवति स्म। अतः पुनः अत्र आगत्य व्याख्यानं तु कर्तव्यमेव। अतः अत्र आगत्य भवतां सः विषयः पूर्णतया स्फुटतां याति। इदानीं भवन्तः पश्यन्तु अत्र व्याख्याता किं कथयति तत्। द्व्यन्तरोपसर्गेभ्योपईत् यस्य उदाहरणम् अधुनैव दृष्टम् अस्माभिः, द्वीपम् इति। इत्यादौ तत्र आदिशब्देन ईदासः इत्यादीनि अपि स्वीकर्तव्यानि, अथवा उदस्थः स्तम्भोः पूर्वस्य इत्यादीनि अपि। इत्यादौ तस्मादित्युत्तरस्य इति परिभाषया परस्य नियमितं कार्यं यत्, नाम परस्य यत् कार्यं कृतं, परस्य किं कार्यं तत्र नियम्यते, अर्थात् ईदादेशः। सम्यक् आसीनः इत्यादौ अपि ईदादेशः, द्वीपम् इत्यादौ अपि ईदादेशः। एकस्मिन्नेव प्रकरणे एतत् सूत्रद्वयं पठितं भवति समीपे एव। नियमितं कार्यं यत् तत् तस्य आदेः एव भवति, न तु अलोन्त्यस्य इत्यस्य, न तु अलोन्त्यस्य इति तदन्तस्य इत्यर्थः। नाम तस्य तदन्तस्य नाम तस्य अन्तस्य न भवति इति, तस्य आदेः एव भवति। तदाह किमाह? अलोन्त्यस्य इत्यस्य अपवादः इति मूले उक्तम्। अलोन्त्यस्य इत्यस्य अपवादः कथम् अपवादः? येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः। नाम उदाहरणाय आस् आन इत्यवस्थायां येन नाप्राप्ते, नाम येन अवश्य, नाम यत्कर्तृकावश्यकप्राप्तौ सत्यां, नाम अत्र अलोन्त्यस्य इत्यस्य अवश्यं प्राप्तिः वर्तते, परन्तु तथापि अत्र कश्चन विधिः आरभ्यते। कः? आदेः परस्य। अतः आदेः परस्य इति अलोन्त्यस्य इत्यस्य अपवादः भवति। नाम विशेषेण आदेः परस्य इति विहितं विशेषशास्त्रं तद् अलोन्त्यस्य इति सामान्यशास्त्रस्य अपवादः भवति अथवा बाधकः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति तत्र अलः इत्यपि अनुवर्तनीयं। क्व? आदेः परस्य इत्यत्र अलः इत्यस्यापि अनुवृत्तिः ग्राह्या। कुतः? तेन द्वीपम् इत्यत्र ईत्वं पान्तसमुदायस्य न भवति इति। यदि अलः इति अनुवृत्त्या आगच्छेत तर्हि नाम
पान्तसमुदायस्य नाम द्वीप् नाम अन्त्यम् अकारं विहाय द्वीप् इत्यस्य समग्रस्यापि तत्र अन्यथा किं स्यात् ईदादेशः स्यात्। तथा चेत् तर्हि तु द्य इत्येव अनिष्टः प्रयोगः स्यात्। अतः अलः अलः इति अनुवर्त्यमाने तु तत्र अप इत्यस्मिन् यः वर्तते आदिः अल् तस्य एव आदेः अलः स्थाने किं भवति यः विहितः आदेशः सः तस्य आदेः एव अलः स्थाने भवति, न तु सर्वस्य स्थाने अथवा न तु पान्तसमुदायस्य स्थाने। यथा अलोन्त्यस्य इत्यनेन अन्त्यस्य विधीयमानः आसीत् खलु आदेशः, तर्हि अन्त्यं विहाय अन्यस्य समग्रस्य एव आदित्वं तत्र गम्येत। नाम अन्त्यम् अप इत्यत्र अन्त्यम् अकारं विहाय अप् इति पकारान्तस्य तत्र आदित्वं गम्येत। अतः तस्य पकारान्तसमुदायस्य स्थाने ईदादेशः न स्यात्, परन्तु आदिः यः केवलः एकः अल् वर्तते तस्य स्थाने एव तत्र ईदादेशः स्यात् इति एतदर्थम् अलोन्त्यस्य इत्यस्मात् सूत्रात् अलः इति अत्र अनुवर्तनीयम्। समीचीनम् इति एतावान् विशेषः आदेः परस्य इत्यस्य सूत्रस्य भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति तत्र अनेकाल्शित् सर्वस्य इति। अत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे द्वे पदे स्तः अनेकाल्शित् इति एकं पदं वर्तते, सर्वस्य इति द्वितीयं पदं वर्तते। समीचीनम्। अत्र कथं विग्रहः कर्तव्यः? अनेकाल्शित् इति समस्तपदं भवति। अस्य समस्तपदस्य विग्रहः कथं विधेयः तद्व्याख्यात्र स्वयमेव उच्यमानं वर्तते। अनेकाल्शित् इति प्रथमाविभक्तेः एकवचने भवति पदं, सर्वस्य इति तु षष्ठीविभक्तेः एकवचनस्थं पदं भवति इति वयं जानीमः एव। समीचीनं। तर्हि किं कथयति चेत् न एकः अनेकः स्पष्टमेव वर्तते। न एकः इति लौकिकविग्रहः, न एकसु इति अलौकिकविग्रहः, नञ् इत्यनेन समासः, नञ् तत्पुरुषसमासः, प्रातिपदिकसंज्ञा सुब्लुक्। न एक इत्यवस्थायां न लोपो नयः इत्यनेन नकारस्य लोपः अत्र भवति। किम् अवशिष्यते? अ एक। पुनः तस्मान्नुडचि इत्यनेन अत्र नुडागमः भवति, मध्ये न आगत्य तिष्ठति। अतः न न एक अनेक इति विस्तरेण वयं नञ् तत्पुरुषसमासपठनवेलायां तत्पुरुषे ज्ञास्यामः। एवं तर्हि अनेकः इति रूपम् इत्थं सिद्ध्यति। न एकः अनेकः तत्र अग्रे उच्यते अनेकः अल् यस्य सः अनेकाल्। आदौ तत्पुरुषः साध्यते, अनन्तरम् अनेकः अल् यस्य सः अनेकाल् इति। अतः अनेकाल् इत्यत्र बहुव्रीहिसमासः वर्तते। कीदृशः बहुव्रीहिसमासः वर्तते? नञ् तत्पुरुषगर्भबहुव्रीहिसमासः अत्र भवति। नाम अस्मिन् अस्य बहुव्रीहेः अपि अन्तः नाम अस्य गर्भे अपि आदौ अस्माभिः नञ् तत्पुरुषः कृतः। समीचीनं। ततः अग्रे षित् इत्यस्य आदौ विग्रहः उच्यते। श इति यस्य सः षित्। समीचीनं। श कीदृशः? तालव्यः। सः इति यस्य सः षित्। ततः अत्र द्वन्द्वः क्रियते। अनेकाल् च षित् च। अनेकाल् षित् इति समाहारद्वन्द्वः भवति। अत्र समाहारः इति द्वन्द्वस्य यः एकः भेदविशेषः सः भवति। अतः एव अत्र एकवचनं नपुंसकत्वं च अस्माभिः ज्ञातव्यम् इत्यर्थः। समीचीनं। शकारः इति यस्य सः षित् तदेव न आहत्य अत्र किम् अस्ति?
द्वन्द्वसमासः वर्तते। तत्रापि नञ्तत्पुरुष बहुव्रीहिगर्भद्वन्द्वसमास। नञ्तत्पुरुष बहुव्रीहि समाहारद्वन्द्व पुनः कथयामि। नञ्तत्पुरुषबहुव्रीहिगर्भसमाहारद्वन्द्वसमासः वर्तते अनेकाल्शित् इत्यस्मिन् पदे। समीचीनं। ते च समासभेदाः इतोपि उत्तरोत्तरं श्रुत्वा विशेषेण तु समासप्रकरणे पाठम् अर्थात् पठित्वा भवताम् अग्रेपि स्पष्टाः भविष्यन्ति। किञ्चित् पूर्वज्ञानं भवताम् अस्ति इति कृत्वा उच्यते, तावदेव। अस्तु, अग्रे किं कथयति? स्पष्टम् इति नाम अनुवर्तनीयपदान्तराभावादिति भावः। नाम किमपि पदम् अत्र नानुवर्तनीयं वर्तते, सूत्रे एव सूत्रार्थः सन्निहितः वर्तते इत्यर्थः। अतः मूले उक्तं किम्? अग्रे पश्यन्तु, स्पष्टम् अस्ति। अनेकाल् यः वर्तते आदेशः अथवा षित् यः वर्तते आदेशः, सः सर्वस्य स्थाने भवति इति। परन्तु आदेशः इति यदि अर्थः स्वीकर्तव्यः, तर्हि सः अर्थः कुतः आगच्छेत्? सः तदर्थं षष्ठी इत्यस्य अनुवृत्तिः तु ग्राह्या एव किल, वा न वा? अतः एव आदेशः इति अर्थः आगच्छेत्। अतः एव तत् प्रथमावृत्त्यादौ षष्ठीस्थाने योग इत्यस्मात् षष्ठी इत्यस्य अनुवृत्तिः अत्र कृता दृश्यते। अतः सः अपि पक्षः एकः बुद्धौ स्थापनीयः। एवं किल? अस्तु, अग्रे किं कथयति तत् पश्यामः। अस्तेर्भूः इत्याद्युदाहरणम् इति। तत्र अस् धातोः भू इति आदेशः भवति इति उदाहरणं भवति। भविता इति प्रयोगः साधनीयः अस् धातोः तत्र लुट् लकारे, एवं किल? अथवा भविष्यति इति वा साधनीयम्। अस् धातोः लृट् लकारे भविष्यति इत्येव रूपं, यत्किमपि उदाहरणं स्वीकर्तुं शक्यते। अतः अस् धातोः स्थाने भू इति आदेशः भवति। यद्यपि भू इति धातुः एकः पृथक् धातुः वर्तते, अस् इति धातुः एकः पृथक् इति धातुः भवति। अतः अस् इत्यस्य स्थाने समग्रस्य स्थाने भू इति आदेशः भवति। कुतः? यतः भू इति यः आदेशः वर्तते, सः आदेशः अनेकाल् वर्तते। सः अनेकाल् कुतः वर्तते? यतः तस्मिन् अनेकः अल् वर्तते। एवं किल? भ इति एकः अल् वर्तते, उ इति अपरः अल् वर्तते। अतः अनेकः अल् अस्ति इति कृत्वा अनेकाल् वर्तते भू इति आदेशः। अतः सः यस्य उक्तः तस्य सर्वस्य स्थाने एव भवति, यस्य स्थाने उक्तः तस्य सर्वस्य स्थाने एव भवति इत्यर्थः। अतः तत्र भविष्यति नाम अस् धातोः स्थाने भू इति आदेशः भवति। ततः तिपि तिप् प्रत्यये परतः स्य इति विकरणे सति च भू धातोः गुणे सति भो स्य ति, तत्र अवादेशे भव इडागमे च सति भव इ स्यति षत्वे सति च भविष्यति इति रूपं भवति। तच्च विस्तरेण अग्रे तिङन्तेषु पठिष्यते। अपरम् आदिशब्देन अन्यानि अपि अत्र बहूनि उदाहरणानि सन्ति। तत् कालक्रमेण सर्वाणि पुरतः आगमिष्यन्ति। सद्यः गतसूत्रे अस्माभिः गतपाठे दृष्टम् एकं किं तस्थस्थमिपान्तान्तन्तामः, तत्रापि एकस्य उदाहरणस्य चर्चा कृता। नाम तत्र लोट् लकारे वा अथवा लङ् लकारे वा अभवतम्, अथवा लोट् लकारे चेत् भवतु भवतां भवन्तु, तत्र भवताम् इत्यस्य रूपस्य साधनाय तत्र तस् प्रत्ययः भवति भूधातोः, तस्य स्थाने ताम् इति आदेशः भवति। केन? तस्थस्थमिपान्तान्तन्तामः। तच्च अनेकाल्त्वात् सर्वस्य स्थाने भवति। यत् ताम् इति आदेशे अनेकः अल् वर्तते, त इति एकः, अपरः आ इति, अपरश्च म इति। अतः तस्य सर्वस्यापि तत्र आदेशो भवति। अतः भवेताम् इत्यादीनि उदाहरणानि सिद्धानि भवन्ति।
अथवा भवताम् इत्यादीनि उदाहरणानि सिद्धानि भवन्ति। अतः तदपि एकम् उदाहरणम् अस्य वर्तते। कस्य? अनेकाल् सर्वस्य। समीचीनम्। अग्रे किं कथयति? ननु अस्धातोः भूः भवति इत्युक्ते कृत्सनस्यैव आदेशः प्राप्तः इति किमर्थमिदं सूत्रम् आरभ्यते? न वा? नाम साक्षात् उक्तमेव खलु, स्थानीयः वर्तते सः अपि साक्षात् उक्तः, तस्य स्थाने भू इति आदेशः भवति इत्यपि साक्षात् सूत्रेण एव उक्तं। केन? अस्तेर्भूः, नाम अस् इति धातोः स्थाने भू इति आदेशः भवति इति कृत्स्नस्यैव, नाम समग्रस्य एव आदेशः। समग्रस्य कस्य? समग्रस्य अस् धातोः स्थाने एव आदेशः प्राप्तः खलु। अतः किमर्थमिदं सूत्रम् आरब्धव्यम्? अस्य सूत्रस्य आरम्भः कुतः इत्यत आह किमाह? अलोन्त्यसूत्रापवादः। नाम अलोन्त्यस्य इति एकं सूत्रम् अग्रे पठिष्यते, तस्य सूत्रस्य अयम् क्षन्तव्यः। अलोन्त्यस्य इति एकं सूत्रं पठितं, तस्य सूत्रस्य अयम् अपवादः भवति इति कथयति। अलोन्त्य इति सूत्रैकदेशानुकरणम् इति पश्यन्तु। मूले व्याख्यायाम् उक्तवान् खलु, नाम तत्र मूले कथमुक्तम्? अलोन्त्यस्य इत्यस्य अपवादः इति। अग्रे किं कथयति? अलोन्त्येति सूत्रैकदेशानुकरणम् इति उक्तवान्। तत्र क्व? अनेकाल् सर्वस्य इत्यत्र पश्यन्तु। अलोन्त्यसूत्रापवादः क्व? अनेकाल् सर्वस्य इत्यत्र। आदेः परस्य इत्यत्र तु समग्रमेव सूत्रम् उक्तमासीत्। किम्? अलोन्त्यस्य इत्यस्यापवादः, तत्र तु समग्रं सूत्रम् उक्तं, परन्तु अत्र किम् उक्तवान्? अनेकाल् सर्वस्य एतदनन्तरं स्पष्टमिति उक्तवान्। तदनन्तरं किम् उक्तवान्? अलोन्त्यसूत्रापवादः, नाम अलोन्त्यस्य इत्यस्य सूत्रस्य अपवादः इत्यर्थः। एवं खलु, नाम अलोन्त्य इति सूत्रैकदेशस्य, नाम सूत्रम् अलोन्त्यस्य इति यत् सूत्रं वर्तते तस्य एकदेशस्य, तस्य एकदेशः कः? अलोन्त्य इति। अनुकरणं, नाम अनुकरणम् अत्र कृतं। कथयति अनुकरणत्वादेव नापशब्दः, नाम अनुकरणमात्रमिदम्, अतः अनुकरणत्वात् इदम् नाम अपशब्दः एषः प्रयुक्तः इति भवद्भिः नावगन्तव्यम्। अनुकरणम् एवं कर्तुं शक्यते, सः अपशब्दत्वम्, अनुकरणम् अपशब्दत्वं न भजते इति कथयति। अधिरीश्वरे इति सूत्रैकदेशस्य प्राग्रीश्वरान्निपाताः इति ग्रहणाल्लिङ्गात् इति ग्रहणलिङ्गात् इति। नाम तत्र क्व? प्राग्रीश्वरान्निपाताः इत्यत्र खलु पठितम् अस्माभिः। तस्मिन् सूत्रे कथयति अधिरीश्वरे इति सूत्रैकदेशस्य, नाम अधिरीश्वरे इत्यस्य सूत्रस्य एकदेशः कथं? रीश्वरात्। तर्हि प्राग्रीश्वरान्निपाताः इति ग्रहणलिङ्गात्, नाम तस्मिन् सूत्रे अपि तत्र अनुकरणं विधाय एव, नाम एकस्य देशस्य तत्रापि यथा अनुकरणं कृत्वा एकदेशस्य तत्र किञ्चन विशिष्टं प्रयोजनं मनसि निधाय रीश्वरात् इति उक्तं। यथा तत्र अस्माभिः तस्य नाम अपशब्दत्वं न स्वीक्रियते, परन्तु तत्र एकदेशस्य अनुकरणं विधाय तत्र तादृशः पाठः कृतः। कुतः? अधिरीश्वरे इति सूत्रात् पूर्वमेव अधिकारः भवतु, ईश्वरे तोसुं कसुनौ इति तृतीयाध्यायं यावत् अधिकारः न गच्छतु इति यथा तत्र, नाम इति यादृशम् अनुकरणं तत्र तादृशमेव अनुकरणमत्र लाघवदृष्ट्या ग्रन्थकारेण उक्तम् इत्यर्थः। नाम अलोन्त्य इति सूत्रस्य अपवादः अयं भवति। परन्तु अलोन्त्यस्य इति यद्यपि मूलशब्दः कः तत्र अलोन्त्यस्य इति, अलोन्त्य इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति तत्र अलोन्त्यस्य इति, परन्तु अत्र तु तस्य एकदेशः एव गृहीतः। किम्? अलोन्त्य इति, अलोन्त्यसूत्रापवादः। परन्तु अलोन्त्य इति अनुकरणत्वेन अपि यदि स्वीकृतम् इदं, तर्हि अनुकरणत्वस्यापि
तत्र विभक्तिगतपरिष्कारः कर्तव्यः इति भाति मम। अथवा अलोन्त्य इति सूत्रापवादः इति वा वक्तव्यम्, अथवा अलोन्त्यः सूत्रापवादः इति वा वक्तव्यम्, अथवा इदं समस्तपदम् इत्येव चिन्तनीयम्। अलोन्त्यसूत्रापवादः नाम अलोन्त्य इति एकदेशः वर्तते यस्मिन् सूत्रे तादृशस्य अलोन्त्यस्य इत्यस्य सूत्रस्य अयम् अपवादः भवति इति। अत्र तथा विशेषः नास्ति, परन्तु चिन्तनीयं तु अस्ति एव खलु, नाम शब्दसाधुत्वं तु चिन्तनीयम् इति कृत्वा तद् इत्थं युक्त्या इदं साधुत्वं व्याख्यात्रा प्रतिपाद्यमानं वर्तते। मूले कृतस्य दीक्षितेन कृतस्य प्रयोगस्य साधुत्वम् एवं रीत्या अत्र प्रतिपाद्यमानं वर्तते। समीचीनम्। अतः एव किम् उक्तवान्, अलोन्त्य इति सूत्रैकदेशानुकरणम्। अस्तु, अनुकरणत्वादेव नापशब्दः अधिरीश्वर इति सूत्र एकदेशस्य प्रागरीश्वरान्यपाताः इति ग्रहणलिङ्गात् इति पठितम्। अस्तु, तर्हि षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्यात् इति यद् अलोन्त्यस्य इत्यनेन उच्यते तस्यापि अपवादत्वम् इदं भजते। किम्? अनेकाल्षित् सर्वस्य। अत्र सर्वत्र तस्यापि प्राप्तिः भवति एव। क्व? अस्तेर्भूः। कस्य? अलोन्त्यस्य इत्यनेन येन न प्राप्ते यो विधिरारभ्यते तस्य अपवादः इति लक्षणानुसारं येन न प्राप्ते नाम येन अवश्यं प्राप्तौ सत्याम्। अतः अलोन्त्यस्य इत्यस्य अत्र प्राप्तिः अस्ति एव। कुतः? षष्ठीनिर्दिष्टस्य इत्युक्तम्। अस्तेः इति तत्र षष्ठी वर्तते, नाम अस् इति धातोः। तर्हि अत्रापि अस् इति धातोः यः अन्त्यः अल् वर्तते स इति, तस्य सवर्णस्य स्थाने एव, नाम स इति व्यञ्जनस्य स्थाने एव भू इति आदेशः स्यात्। अतः अवश्यं प्राप्तौ सत्यां तत्र अनेकाल्षित् सर्वस्य इत्यनेन सूत्रेण तस्य बाधः क्रियते। या परिभाषा तत्र आरब्धा वर्तते। यो विधिरारभ्यते, कः विधिः आरभ्यते? अनेकाल्षित् सर्वस्य इति आरभ्यते। अतः अयं विधिः अलोन्त्यस्य इत्यस्य अपवादः भवति इति अत्र एतावता अस्माभिः अस्य सूत्रस्य प्रयोजनं ज्ञातम्। एकम् उदाहरणं दृष्टम्। इदानीं मूले अग्रिमा पङ्क्तिः अवगन्तव्या वर्तते। अस्य सूत्रस्य अग्रिमा अन्तिमा च पङ्क्तिः भवति किम्? अष्टाभ्य औष् इत्यादौ आदेः परस्य इत्येतदपि परत्वादनेन बाध्यते इति। अस्याः पङ्क्तेः अस्माभिः समन्वयनं कर्तव्यं वर्तते। अपि च एतां पङ्क्तिं सम्यक् विज्ञाय वयम् अग्रे बहुषु स्थानेषु पठिष्यमाणां व्यवस्थाम् एतत् पङ्क्तिव्याजेन अथवा एतत् पङ्क्तिं पुरस्कृत्य वयं ज्ञास्यामः। अतः अवधानेन अग्रिमः विचारः अस्माभिः अवगन्तव्यः। समीचीनं। कथयति स्यादेतत् नाम एवं स्यात्, किं स्यात्? इदानीम् अवतरणिकारूपेण नाम अग्रिमायाः पङ्क्तेः बोधनाय अवतरणिकायाम् अथवा प्रस्तावनायां यदपेक्ष्यते तदिदानीम् उच्यमानं वर्तते एतेन। किं कथयति? अष्टनशब्दात् जसिषसि च अष्टन आविभक्तौ इति आत्वे अष्टा अस् इति स्थिते अष्टाभ्य औष् इति कृताकारात् अष्टनः परयोर्जश्रसोः विधीयमानः औषादेशः अलोन्त्यस्य इति बाधित्वा आदेः परस्य इति आदेरकारस्य नाम आदेः अकारस्य प्राप्तः अनेकाल्त्वाच्च सर्वादेशः प्राप्तः। एवम् अतोभिस ऐस् इत्यादावपि। अस्तु, अनयोः द्वयोः अपि पङ्क्त्योः एका पङ्क्तिः तु तत्र अष्टन् शब्दात् जसिषसि इत्यतः आरभ्य सर्वादेशः प्राप्तः एतावत्पर्यन्तम्। एवं द्वितीया पङ्क्तिः का? एवम् अतोभिस् ऐस् इत्यादावपि इति पङ्क्तिद्वयस्य अभिप्रायं ज्ञातुम् अथवा अर्थस्पष्टतां कर्तुम् आदौ अस्माभिः
अष्टाभ्य औष् इति यद् सूत्रम्, अपि च अतोभिस् ऐस् इति यत् सूत्रम्, अनयोः द्वयोः सूत्रयोः अर्थः, अनयोः च एकम् एकम् उदाहरणम् अस्माभिः ज्ञातव्यम् अस्ति। समीचीनम्। आम्, अष्टाभ्य औष् इति सूत्रं किं कथयति तद् भवन्तः सामान्येन शृण्वन्तु। तेन उच्यते कृदाकारात् अष्टनशब्दात् परस्य जस् इत्यस्य स्थाने अपि च शस् इत्यस्य स्थाने औष् इति आदेशः भवति। समीचीनं। तत्र रूपं साधनीयम् अस्ति अस्माभिः। अष्टौ इति रूपं। किं रूपम्? अष्टौ इति। सा काचित् विकल्पव्यवस्था वर्तते। अष्टजनाः सन्ति इत्यपि प्रयोगः भवति। अष्टौ जनाः सन्ति इत्यपि प्रयोगः भवति। अष्ट इत्यस्य शब्दस्य अथवा इत्यस्य पदस्य यः अर्थः स एव अर्थः अष्टौ इत्यस्य अपि भवति। समीचीनम्। उभयत्रापि मूलशब्दः कः? अष्टन् इति। किमन्तः एषः शब्दः? नकारान्तः। पुनश्च कीदृशः एषः शब्दः? सङ्ख्याशब्दः, सङ्ख्यावाचकः शब्दः एषः अष्टन् इति शब्दः भवति। तत्र अष्ट इति नाम अष्टन् इति शब्दस्य रूपाणि केवलं बहुवचने एव भवन्ति। अस्य रूपाणि एवं भवन्ति। अष्ट, अष्ट अथवा अष्टौ नाम अष्ट इति क्षन्तव्यः। अष्ट इति तत्र बहुवचने, प्रथमाविभक्तेः बहुवचने, केवलबहुवचने एव भवति। द्वितीयाविभक्तौ अष्ट इति, अथवा प्रथमाविभक्तौ बहुवचने एव अष्टौ इति वा अष्टौ इति वा। तदनन्तरं तृतीया अष्टभिः, चतुर्थी अष्टभ्यः, पञ्चमी अष्टभ्यः, षष्ठी अष्टानां, सप्तमी अष्टसु, एवं रीत्या रूपाणि भवन्ति। तत्र प्रथमाविभक्तौ द्वितीयाविभक्तौ च नित्यबहुवचने रूपद्वयं दृश्यते। प्रथमाविभक्तौ अष्टौ, अष्ट इत्यपि भवति, अष्टौ इत्यपि भवति। द्वितीयायां विभक्तौ अपि अष्ट इत्यपि भवति, अष्टौ इत्यपि भवति। तत्र अष्ट इत्यस्य रूपसिद्धिं तु वयं तत्रैव कुर्मः यत्र तस्य प्रसङ्गः अग्रे आगमिष्यति शब्दाधिकारप्रकरणे। अधुना वयम् अत्र अष्टौ इति रूपं पश्यामः। तत्र अष्टन् इति नकारान्तात् शब्दात् जस् प्रत्ययः परतः भवति। बहुवचने कः प्रत्ययः भवति? प्रथमाविभक्तौ जस्, अथवा कः प्रत्ययः भवति? शस्। जस् शस्। जस् शस् इत्यवस्थायाम् एकं सूत्रम् अग्रे पठिष्यते। अष्टन आविभक्तौ, नाम विभक्तौ परतः अष्टन् शब्दस्य, नाम जस् इति प्रत्यये परतः अथवा शस् इति प्रत्यये परतः अष्टन् शब्दस्य आ इति अन्तादेशः भवति। अतः अष्टन् इत्यस्य न इत्यस्य स्थाने आ इति भवति। अष्ट आ जस्। भवन्तः जसि परतः एकम् उदाहरणम् अवगच्छन्तु। शसि परतः अपि साक्षात् एवमेव समाना एव प्रक्रिया वर्तते। प्रत्ययभेदः, अन्या प्रक्रिया समाना। अतः अष्टन् जस् आकारः कृतः केन? अष्टन आविभक्तौ इत्यनेन। अष्ट आ जस्। तदनन्तरं सवर्णदीर्घः अष्टा जस्। अष्टाजस् इत्यवस्थायां तत्र एकं सूत्रम् अष्टाभ्य औष्, नाम कृदाकारात्
अष्टन् इति शब्दात् नाम तादृशः अष्टनशब्दः यस्य अन्त्यस्य आकारादेशः विहितः भवति तादृशात् जसि परतः तादृशात् परः यः जस् वर्तते अथवा शस् वर्तते तयोः द्वयोः स्थाने कः आदेशः भवति? औष् इति आदेशः भवति। समीचीनं। समग्रस्य औष् इति षित् वर्तते, श इत्यस्य सह षित् औ इत्येव अवशिष्यते। औष् इति षित् वर्तते, अतः सर्वस्यापि तत्र जसः स्थाने अथवा सर्वस्यापि शसः स्थाने औष् इति आदेशः भवति, तस्य औ इति अवशिष्यते। अतः का स्थितिः जायते? अष्टा औ। अष्टा औ इत्यनेन अग्रे सूत्रं पठिष्यते अस्माभिः वृद्धिरेचि। तेन सूत्रेण वृद्धिरेकादेशः भवति। आ औ अनयोः स्थाने औ इति वृद्धिवर्णः आगत्य तिष्ठति, अतः अष्टौ इति रूपं सिद्धं भवति। द्वितीया विभक्तौ अपि अष्टौ इति शसस्थाने औष् इति आदेशः भवति, तस्य औ इति अवशिष्यते, अतः अष्टौ इति रूपं द्वितीयायां विभक्तौ अपि सिद्धं भवति। समीचीनम्। अतः प्रथमाविभक्तौ अपि अष्टौ, द्वितीयाविभक्तावपि अष्टौ इति रूपं भवति। अत्र अस्माभिः मुख्यं कार्यं यद् बुद्धौ स्थापनीयं तद् किं वर्तते? यत् अत्र समग्रस्य जस् इत्यस्य स्थाने जसः किम् अवशिष्यते? अस्। एवमेव शस् इति प्रत्ययस्यापि किम् अवशिष्यते? अस्। तस्य सर्वस्य कुतः? यतः जसि जकारस्य इतसंज्ञा भवति, शसि शकारस्य इतसंज्ञा भवति, अतः अस् इति अवशिष्यते। तस्य अस् इत्यस्य स्थाने औ इति आदेशः, नाम समग्रस्य अस् इत्यस्य स्थाने औ इति आदेशः भवति। कुतः? अनेकाल् षित् सर्वस्य। अनेकाल् सर्वस्य स्थाने भवति, तस्य तु उदाहरणम् अस्माभिः दृष्टम्, अस्तेर्भूः अथवा तस्थस्थमिपान्तान्तन्तामः इत्यादिषु, परन्तु षितः इदम् उदाहरणम्। अतः अत्र समग्रस्य अस् इत्यस्य स्थाने औ इति भवति। अतः कुतः? यतः सः षित् अपि सर्वस्य स्थाने भवति, अतः समग्रस्य अस् इत्यस्य स्थाने अर्थात् जस् इत्यस्य स्थाने अथवा शस् इत्यस्य स्थाने औष् इति आदेशे सति अष्टौ इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। एवमेव आगच्छन्तु अतोभिस् ऐस् इति सूत्रं प्रति। तस्मिन् सूत्रे पश्यन्तु, अतोभिस् ऐस् इत्यत्र उदाहरणं स्वीकुर्मः। तस्य उदाहरणं भवति बालकैः इति अथवा रामैः इत्यपि तस्य उदाहरणं भवति। समीचीनम्। अतः तत्र रामशब्दात् तृतीया विभक्तिः भवति, बहुवचनं भवति। रामशब्दात् तृतीया विभक्तौ बहुवचने कः प्रत्ययः? भिस् प्रत्ययः। समीचीनं। राम भिस् इत्यवस्थायाम् अतोभिस् ऐस् इति सूत्रं किं कथयति? अदन्तात् अङ्गात् परस्य भिस् इत्यस्य स्थाने ऐस् इति आदेशः भवति। एवं खलु? तत्र अतः इति पञ्चमी वर्तते, अतः अदन्तात् अङ्गात् परस्य इति अर्थः लभ्यते। यः भिस् वर्तते तस्य स्थाने ऐस् इति आदेशः भवति। अत्र यः ऐस् इति आदेशः अस्ति, सः आदेशः समग्रस्य अपि भिस् इति प्रत्ययस्य स्थाने भवति। समीचीनम्। अतः राम भिस् इत्यवस्थायां सर्वस्यापि भिस् इत्यस्य स्थाने ऐस् इति भवति। अतः का स्थितिः लभ्यते? राम ऐस्। राम ऐस् इत्यवस्थायां वृद्धिरेकादेशः भवति। केन सूत्रेण? वृद्धिरेचि इत्यनेन। किं सिद्ध्यति? रामैस् इति स्थितिः लभ्यते। ततः सकारस्य सस्येरुत्वे विसर्गे सति, नाम ऐस् इत्यस्य सस्येरुत्वे विसर्गे सति रामैः इति रूपं सिद्धं भवति। समीचीनम्। इति अष्टाभ्य औष् इत्यस्य उदाहरणम् अष्टौ इति अस्माभिः साधितम्। अतोभिस् ऐस् इत्यस्य उदाहरणं रामैः इति अस्माभिः साधितम्।
उदाहरणानि अवगतानि सूत्रयोः नाम अष्टाभ्य औष् इत्यनयोः सूत्रयोः कथं प्रवृत्तिः भवति तदपि अस्माभिः अवगतं। किञ्च उदाहरणं भवति तत्तु अस्माभिः साधितम् एव। अतोभिस् ऐस् इत्यस्यापि सूत्रस्य अर्थः सामान्येन दृष्टः, अपि च तस्य उदाहरणं रामैः इत्यपि अस्माभिः साधितम्। अधुना सिद्धान्ते प्रवेष्टव्यम् अस्ति। नाम अग्रिमायाः पङ्क्तेः या अवतरणिका अस्ति सा अवतरणिका आदौ अवगन्तव्या, पूर्वपक्षः कश्चन उपस्थापनीयः, ततः परं तत्र अस्माभिः सिद्धान्ते प्रवेशः कर्तव्यः वर्तते। पुनः आगच्छन्तु तत्रैव क्व स्यादेतत् इत्यत्र किं पश्यन्तु। अष्टनशब्दात् जसि शसि च, नाम अष्टन इति नकारान्तात् जस् प्रत्यये परतः शस् प्रत्यये परतः अष्टन आविभक्तौ, नाम एतेन सूत्रेण अष्टन इत्यस्य सूत्रस्य नकारस्य स्थाने आत्वे कृते तदेव कथयति इति आत्वे अष्टा अस्, उभयत्र अस् इत्येव खलु अवशिष्यते, जस् इत्यस्यापि अस् अवशिष्यते, शस् इत्यस्यापि अस् इत्येव अवशिष्यते। अष्टा अस् इति स्थिते अष्टाभ्य औष् इति कृताकारात्, नाम कृतः आकारः यस्य सः कृताकारः, सः कः? अष्टन इति शब्दः यः इदानीम् अष्टा इति रूपेण अस्माकं सविधे लब्धः वर्तते। कृताकारात् अष्टनः परयोः जस् शसोः, जस् शसोः अर्थात् जस् इत्यस्य अथवा शस् इत्यस्य च विधीयमानः औषादेशः, यः औषादेशः वर्तते सः अलोन्त्यस्य इति बाधित्वा, नाम अलोन्त्यस्य इत्यस्य अपवादः कः वर्तते? आदेः परस्य, आदेः परस्य इत्यत्र पठितं खलु अस्माभिः। अलोन्त्यस्य इत्यस्य अपवादः, नाम अलोन्त्यस्य इत्यस्याः परिभाषायाः अपवादः भवति। नाम तत्र औषादेशः यः वर्तते सः कस्य उक्तः? जसः स्थाने उक्तः अथवा शसः स्थाने उक्तः। अतः षष्ठीनिर्दिष्टत्वात् आदौ तत्र अलोन्त्यस्य इति प्रवर्तते। अलोन्त्यस्य कथयति मया एषः औष् इति आदेशः अन्त्यस्य स्थाने कर्तव्यः। नाम अस् इत्यस्य अन्त्यः यः वर्तते कः? स, तस्य स्थाने कर्तव्यः। परन्तु तत्र तस्यापि अपवादः उपतिष्ठते। कः? आदेः परस्य इति। आदेः परस्य कथयति न भोः त्वम् अत्र प्रवृत्तिं नार्हति, अत्र मया प्रवृत्तिः कर्तव्या। नाम परस्य यद्विहितं तत्तस्य आदेः बोध्यम् इति खलु। यथा आसीनः इत्यादिषु अथवा द्वीपम् इत्यादिषु अस्माभिः तस्य प्रवृत्तिः दृष्टा, तद्वत् अत्रापि तत्सूत्रं प्रवृत्तिं कर्तुं धावति। नाम न औष् इति आदेशः अन्त्यस्य न, परन्तु आदेः भवतु। नाम अस् इत्यत्र जस् अथवा शस् इत्यस्य अवशिष्टः यः अस्, तस्य यः वर्तते आदिः कः? अ, तस्य स्थाने एव भवतु, तदेव कथयति। आदेः परस्य इति इत्यादेः अकारस्य प्राप्तः, नाम अस् इत्यस्य यः आदिः वर्तते अकारः, तस्य अकारस्य सः आदेशः प्राप्तः। परन्तु तस्य आदेः अपि सः आदेशः नापेक्षितः, परन्तु प्राप्तः। आदेः अकारस्य प्राप्तः, अनेकाल्त्वाच्च सर्वादेशः प्राप्तः। नाम तत्र सूत्रद्वयस्य प्राप्तिः जाता वर्तते। आदेः परस्य कथयति न मया तु अस् इत्यस्य आद्यस्य अकारस्य एव औष् इति आदेशः कर्तव्यः। परन्तु तस्य आदेः अकारस्य यदि औष् स्यात् तर्हि का स्थितिः स्यात्? अष्ट औस्, नाम अस् इत्यस्य सकारस्तु तथैव खलु अवशिष्यते। अतः अष्ट औस् इत्यवस्थायां वृद्धौ सत्याम् अष्टौस्, पुनः सस्य ऋत्वे विसर्गे सति अष्टौः इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः? अष्टौ इत्येव प्रयोगः, औकारान्तः एव प्रयोगः अपेक्षितः। अतः आदेः परस्य तु कथयति मया अस्य आद्यस्य एव अकारस्य स्थाने औष् इति आदेशः कर्तव्यः। परन्तु अनेकार्चित् सर्वस्य कथयति कुतः? यत् मया तु सर्वस्य अपि आदेशः कर्तव्यः। नाम अत्र अलोन्त्यस्य इति सूत्रं प्रबाध्य सूत्रद्वयस्य प्रवृत्तिः जायमाना वर्तते। अलोन्त्यस्य कुतः? अलोन्त्यस्य इत्यस्य अपवादद्वयं वर्तते। एकः अपवादः वर्तते तस्य, नाम एकः शत्रुः वर्तते तस्य
आदेः परस्य, अपरः शत्रुः वर्तते अनेकाल्शित् सर्वस्य, अतः अपवादद्वयं तत्र प्राप्तं। तर्हि अपवादद्वये सति तत्र किं कर्तव्यं, कस्य प्रवृत्त्या तत्र भाव्यं, किं तत्र आदेः परस्य इत्यस्य प्रवृत्तिः स्यात् अथवा अनेकाल्शित् सर्वस्य इत्यस्य प्रवृत्तिः स्यात् इति जिज्ञासायां तत्र अग्रे सिद्धान्तः वक्ष्यते। परन्तु एषा जिज्ञासा अधुना बुद्धौ स्थापनीया। सिद्धान्तः वक्ष्यते परन्तु एतावत्पर्यन्तं नाम अपवादद्वयस्यापि प्राप्तिः जाता वर्तते। अपवादद्वयमपि कस्य अपवादभूतं वर्तते, अलोन्त्यस्य इत्यस्य अपवादद्वयमिदं वर्तते। किम्, आदेः परस्य अनेकाल्शित् सर्वस्य, तत्र अनयोः उभयोः अपि कस्य तत्र प्रवृत्तिः स्यात् इति वक्ष्यते। परन्तु एतावत्पर्यन्तं यः पूर्वपक्षः स्थापितः अथवा यच्चिन्तनं, या अवतरणिका एतावत् स्थापिता तद्बुद्धौ स्थापयन्तु। इदानीम् आगच्छन्तु अग्रिमां पङ्क्तिं प्रति। किं कथयति, एवम् अतोभिस् ऐस् इत्यादावपि, अतोभिस् ऐस् इत्यत्रापि तथैव। तत्र किम् उच्यते, अदन्तात् अङ्गात् परस्य भिसः ऐस् स्यात् इत्युच्यते। तत्रापि अलोन्त्यस्य इति आगत्य कथयति, षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः स्यात्। अदन्तात् परस्य भवतु इति तु तस्मादिच्चिच्चरस्य इत्यनेन उक्तं, परन्तु अलोन्त्यस्य इति कथयति। किं कथयति, अन्त्यस्य आदेशः स्यात्। नाम भिस् इत्यत्र यः अन्त्यः वर्तते सकारः, तस्य स्थाने एव ऐस् इति आदेशः स्यात्। परन्तु तथा यदि स्यात् तर्हि तु अनिष्टः प्रयोगः खलु लब्धः भविष्यति। तर्हि तु राम भी ऐस् यण् भविष्यति, राम भ्यैस्। ततश्च सस्य ऋत्वविसर्गे सति रामभ्यैः इति अनिष्टः प्रयोगः भविष्यति, सः तु नापेक्षितः। अतः तत्र तस्य अपवादः आदौ तिष्ठति एकः, कः, आदेः परस्य यद्विहितं, नाम तत्र अदन्तात् अङ्गात् राम इत्यस्मात् अदन्तात् अङ्गात् परस्य, नाम परः कः, भिस्, तस्य यद्विहितं तत् तस्य आदेः एव भवतु इति कथयति। कः, आदेः परस्य। परन्तु तथा यदि स्यात् तर्हि किं स्यात्, तर्हि भिस् इत्यस्य यः आद्यः वर्तते, कः तस्य आद्यः वर्तते, भकारः वर्तते, तस्य भकारस्य स्थाने एव ऐस् इति आदेशः स्यात्। तर्हि का स्थितिः स्यात्, राम ऐस् इस्, भिस् इत्यस्य इस् तु अवशिष्यते एव खलु, राम भिस्, राम ऐस् इस्, राम ऐसिस्, वृद्धिः रामैसिस्, सस्य ऋत्विसर्गे सति रामैसिः, ऐसिस् इति खलु, रामैसिः इति अनिष्टः प्रयोगः स्यात्। सः तु नापेक्षितः, प्रयोगः तु रामैः इत्येव अपेक्षितः। ततः अनेकाल्शित् सर्वस्य इत्यपि अपवादः प्राप्तः। कस्य, अलोन्त्यस्य इत्यस्य। सः कथयति, न, अनेकाल् अस्ति एषः, कः, भिस्, ऐस् इति आदेशः अनेकाल् अस्ति, अतः सर्वस्य स्थाने भवतु, नाम समग्रस्यापि भिस् इत्यस्य स्थाने भवतु इति तेन उच्यते। तर्हि उभयोः मध्ये कस्य प्रवृत्तिः, अतः अष्टाभ्य औष् इत्यत्र अस् इत्यस्य आद्यस्य स्थाने नाम अस् इत्यस्य अकारस्य आदेः स्थाने औष् इति आदेशः वा अथवा सर्वस्य स्थाने। एवमेव अतो भिस् ऐस् इत्यत्र भिस् इत्यस्य आद्यस्य भकारस्य स्थाने ऐस् इति आदेशः वा अथवा सर्वस्य स्थाने। कस्य विषयः अत्र कर्तव्यः, कस्य विधानम् अङ्गीकर्तव्यम्, आदेः परस्य इति प्रवर्तताम् अथवा अनेकाल्शित् सर्वस्य इति प्रवर्तताम् इति जिज्ञासायां जातायां तत्र कथयति अग्रे, तत्र कतरच्छास्त्रं बाध्यं कतरच्च प्रवर्तते इत्यत्र किं विनिगमकम्, नाम अलोन्त्यस्य इति प्रबाध्य आदेः परस्य इति प्रवर्तेत वा इति प्रवर्ततां वा अथवा अनेकाल्शित् सर्वस्य इति प्रवर्ततां वा, नाम कतरच्छास्त्रं बाध्यम् एवं खलु। नाम आदेः परस्य अनेकाल्शित् सर्वस्य इत्यनयोः मध्ये अपि कस्य बाधः भवतु, कतरच्च प्रवर्तते, कस्य च प्रवृत्तिः स्यात् इत्यत्र किं विनिगमकम्, इत्यत्र किं विनिगमकं वर्तते, किं प्रमाणं वर्तते।
यत्र अपवादद्वयम् उपस्थितं वर्तते कस्यचित् सामान्यस्य शास्त्रस्य, सामान्यं शास्त्रम् अलोन्त्यस्य, तस्य अपवादद्वयं किम् उपस्थितम् आदेः परस्य अनेकाल्शित् सर्वस्य च। तर्हि एतत् अपवादद्वये अपि कस्य बाधः भविष्यति, केन च बाधः भविष्यति इत्यत्र किं विनिगमकम्। यत्र अपवादद्वये मिथः युद्धं जातं वर्तते तत्र कस्य प्रवृत्तिः स्यात् इति चेत् तत्र कथयति अष्टाभ्य औष् इत्यादौ इति मूलं प्रति गच्छन्तु। अष्टाभ्य औष् इत्यादौ आदेः परस्य इति एतदपि परत्वात् अनेन बाध्यते इत्यर्थः। नाम परत्वात् परशास्त्रस्य तत्र बलत्वं भवति, तत्र विप्रतिषेधे परं कार्यम् इति अग्रे पठिष्यते। तेन एषा व्यवस्था इतोपि स्पष्टतां गमिष्यति। परन्तु अत्र तावत् यः पूर्वपक्षः उभयत्रापि स्थापितः, यद्यपि जानीमः वयम् अनेकाल्शित् सर्वस्य इत्यस्य एव प्रवृत्तिः भविष्यति, तथापि यः पूर्वपक्षः अत्र उपस्थापितः तं पूर्वपक्षम् उभयत्रापि, नाम अष्टाभ्य औष् इत्यस्य विषये अपि अतोभिस् औस् इत्यस्य विषये अपि तं वयं बुद्धौ स्थापयामः। अग्रिमा या पङ्क्तिः उक्ता वर्तते तस्याः पङ्क्तेः अवगमनपूर्वकम् अस्य पूर्वपक्षस्य वयं निरासम् अग्रिमपाठे करिष्यामः। अतः एतावन्तं विषयम् एव अद्य वयं पठामः। अद्य अनेकाल्शित् सर्वस्य इत्यस्य विषये अवशिष्टं विचारं वयम् अग्रिमे पाठे करिष्यामः। तत्र अस्ति श्रोतव्यम् इतोपि। अस्तु, मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च षोडशः पाठः परिभाषाप्रकरणस्य अपि सम्पन्नतां याति। नमः सर्वेभ्यः श्रोतृभ्यः।